ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं एकत्रिंशं दशकं बलिविध्वंसनं त्रिविक्रमस्वरूपम्। प्रीत्या दैत्यः तव तनुमहः प्रेक्षणात् सर्वतापि त्वामाराध्यन् अजितरचयन् अञ्जलिं सञ्जगाद। मत्तः किं ते समभिलषितं विप्रसूनो वदत्वं व्यक्तं भक्तं भवनमवनीं वापि सर्वं प्रदास्ये। ताम् अक्षीणां बलिगिरम् उपाकर्ण्य कारुण्यपूर्णोऽपि अस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासि तत्त्वं सर्वं देहीति तु निगदिते कस्य हास्यं न वा स्यात्। विश्वेशं मां त्रिपदमिह किं याचसे बालिशस्त्वं सर्वां भूमिं वृणु किममुनेति यालपत्त्वां सदृप्यन्। यस्मादर्पात् त्रिपदपरिपूर्त्यक्षमक्षेपवादान् बन्धं चासावगमत् अत दर्होऽपि गाढोपशान्त्यै। पादत्रय्या यदि न मुदितो विष्टपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातुकामे ततोऽयं। दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणात्तं मामादेयं हर्ययमिति व्यक्तमेवाबभाषे। याचत्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यं चित्रं चित्रं सकलमपि सः प्रार्पयत्तोयपूर्वम्। निस्सन्देहं दितिकुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाने मुमुचुऋषयः सामरा पुष्पवर्षं। दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृदतवधीकृत्य विश्वाण्डभाण्डम्। त्वत्पादाग्रं निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डीतोयै असिचत् अपुनात् यज्जलं विश्वलोकान्। हर्षोत्कर्षात् सुबहुननृते केचरै उत्सवेऽस्मिन् भेरीं निघ्नन् भुवनमचरत् जाम्बवान् भक्तिशाली। तावद्दैत्यास्तु अनुमतिमृते भर्तु आरब्धयुद्धाः देवोपेतैर्भवदनुचरै सङ्गता भङ्गमापन्। कालात्मायं वसति पुरतो यद्वशात् प्राग्जिता स्मः किं वो युद्धैरिति बलिगिरा तेतपातालमापुः। पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः तार्तीयीकं दिश मम पदं किं न विश्वेश्वरोऽसि। पादं मूर्ध्नि प्रणय भगवन् नित्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवीत्वाम्। दर्पोच्चित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात्। मत्सायुज्यं भज च पुनरित्यन्वगृह्णा बलिं तं विप्रैः सन्तानितमखवरः पाहि वातालयेश। ॐ तत्सत् इति श्रीमन्नारायणीये एकत्रिंशं दशकं समाप्तं। श्रीहरये नमः। रमारमण गोविन्द गोविन्द। श्रीकृष्णार्पणमस्तु।